पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। मम नाम भवतः नाम भवत्याः नाम भवान् कुतः अस्ति भवती कुतः अस्ति अहं मुम्बईतः अस्मि रामः रामाः रामः पठति रामाः पठन्ति सीता पठति सीताः पठन्ति पठति लिखति गच्छति आगच्छति हसति क्रन्दति अस्ति नास्ति पुस्तकम् अस्ति अक्षरं नास्ति पुस्तकम् अस्ति अक्षरं नास्ति जलकूपी अस्ति जलकूपी अस्ति जलं नास्ति अस्ति नास्ति आम वा न दूरवाणी वा आम दूरवाणी उत चलभाषा चलभाषः गीता वा आम गीता फलं वा न फलं न पुष्पम् उपनेत्रं वा न उपनेत्रं न घटी एतत् सर्वम् अस्माभिः दृष्टम् इदानीं गीतं गायाम अत्र कः अस्ति अस्तु कः गातुमिच्छति शीघ्रं स्क्रीनवर दिसते तुम्हाला आम न आम आम कम गातुमिच्छति शीघ्रं का गातुमिच्छति अंजलि महोदय हा शूरा ओके लास्ट नवीन स्टांजा घेऊ डायरेक्ट वेळ नाही धन कामना धन कामना सुख वासना सुख वासना न च वंचना हृदये न च वंचना हृदये ऊर्जस्वला ऊर्जस्वला वर्चस्वला वर्चस्वला अतिनिश्चला विजयी अतिनिश्चला विजये उत्तमं खर्जत गायले ठीक आहे धन एकम अहम एव गास्यामि गायामि धन कामना सुख वासना न च वंचना हृदये ऊर्जस्वला वर्चस्वला अतिनिश्चला विजयी शूरावयम् शूरावयं धीरावयं वीरावयं सुतरां गुणशालिनो बलशालिनो नयगामिनो नितराम्। अस्तु अद्य सम्भाषणवर्गस्य चतुर्थः दिवसः।
अद्य अद्य चतुर्थः दिवसः प्रथमः द्वितीयः तृतीयः चतुर्थः अद्य चतुर्थः दिवसः अस्ति तृतीयः दिवसः नास्ति अद्य चतुर्थः दिवसः अस्ति वयं राम शब्दं दृष्टवन्तः वयं सीता शब्दम् अपि दृष्टवन्तः इतोपि सरलं वयं पुल्लिङ्गं शब्दं दृष्टवन्तः वयं स्त्रीलिङ्गं शब्दम् अपि दृष्टवन्तः अद्य किं लिङ्गम् अद्य नपुंसकलिङ्गं द्रक्ष्यामः अद्य नपुंसकलिङ्गं पश्यामः सरलमस्ति सर्वे पश्यन्तु अस्तु एकमेकं पश्यामः छत्रं छत्रं भिन्नमस्ति छात्रं भिन्नमस्ति छत्रं भिन्नमस्ति छात्रं भिन्नमस्ति छत्रं छत्रम् इत्युक्ते छत्री अम्ब्रेला छत्रं नपुंसकलिङ्गः शब्दः अस्ति छत्रं कः पठितुम् इच्छति शीघ्रं उच्चैः पठतु छत्रम् अग्रिमं चित्रं क्रीडनम् एकमेकम् एकेन छात्रेण एकया छात्रया पठनीयं चित्रं शब्दः पठनीयः क्रीडनकम् इत्युक्ते किं मराठी भाषायां किं वदामः खेळणी एकम् अस्ति चेत् क्रीडनकं बहु अस्ति चेत् कथं वदनीयं द्रक्ष्यामः समयात् पूर्वम् आगच्छन्तु अतः क्रीडनकम् अग्रे कः पठितुम् इच्छति शीघ्रं मित्रं वस्त्रम् इति न पठनीयः वस्त्रम् इति न पठनीयः शब्दः न पठनीयः वस्त्रम् अस्तु वस्त्रम् अत्र अस्मिन् शब्दे त्र अस्ति त्र वस्त्रं न तु वस्त्रं सम्यक् स्पष्टमस्ति वस्त्रम् अस्तु शीतकम् शीतकम् अस्तु अग्रे पश्यामः पुष्पम् फलम् सर्वे पठन्तु पर्णम् अत्र न नास्ति अण अस्ति व्यजनम् वाहनम् एकवारं पुनः शीघ्रम् अहमेव उच्चारणं करोमि सर्वे ध्यानेन शृण्वन्तु स्मरन्तु अपि स्मरणम् आवश्यकम् स्मरणात् पूर्वं श्रवणम् आवश्यकम् अस्तु छत्रं क्रीडनकं मित्रं वस्त्रं शीतकं पुष्पं फलं पर्णं व्यजनं वाहनं सम्यक् अस्तु
इदानीं बहुवचनं पश्यामः। म्यूट् करोतु, तूष्णीं भवतु। हा, अस्तु। पुष्पं बहुवचने किं भविष्यति? सर्वे पश्यन्तु। पुष्पाणि, पुष्पं पुष्पाणि, पश्यतु। कंकणं, कंकणं, कंकणानि, किमस्ति? कंकणानि। पुष्पं पुष्पाणि, कंकणं कंकणानि। वदतु। फलं फलानि। फलं फलानि। हा, करवस्त्रं वस्त्रं करवस्त्राणि करवस्त्राणि वा वस्त्राणि। फलं फलानि, वस्त्रं वस्त्राणि। एकवारं पश्यामः। इतोपि नूतनाः शब्दाः अस्माकं कोशे योजयन्तु। कोशे डिक्शनरी योजयन्तु, जोडा। अजून शब्द जोडा। वस्त्रं बहुवचने किं भविष्यति? वस्त्राणि। द्वारं वदन्तु। द्वाराणि द्वाराणि। तूष्णीं कक्षायां मा भवन्तु। व्यजनं व्यजनानि पत्रं पत्राणि पुष्पं पुष्पाणि पुष्पाणि। औषधं औषधानि। उद्यानं उद्यानानि। आननं आननानि सगळ्यांनी बोला। सर्वे वदन्तु। उदरं उदराणि उपवनं उपवनानि अक्षरं अक्षराणि काव्यं काव्यानि काव्यानि। गात्रं गात्रम् अवयवः अवयवाः। गात्रं। घृतं घृतानि। घृतम् इत्युक्ते तूप। चक्रं चक्राणि चक्राणि। तृणं दुग्धं दुग्धानि अनकाउंटेबल नाउन बट फाइन। धनं धनानि धान्यं। धान्यानि इदानीं बहुवचनं वदामि। भवन्तः सर्वे एकवचने परिवर्तनं कुर्वन्तु। नगराणि नगरं नगराणि नगरं। नगरं सोपानानि सोपानं सोपानानि। बापरे। फलं पात्रं पात्राणि पात्राणि। भवनानि भवनं भवनं। नीडानि। नीडानि हाँ, यदि अर्थं न जानन्ति तर्हि पृच्छन्तु। यदि अर्थं नीड घरट नीडानि। क्षेत्राणि क्षेत्रं। शाकानि शाकं भाजी। ओके। वदनानि वदनं वदनं। मोदकानि मोदकं मोदकं। लोचनानि लोचनं लोचनं। मूल्यानि मूल्यं मूल्यं। पंजरानि पंजरं पंजरम। ओके। छिद्राणि होल। छिद्राणि चित्रं अस्तु। आभरणानि आभरणं
आभरणम् इतोपि सम्यक् अस्तु अद्य अस्माभिः किं दृष्टम् अस्माभिः नपुंसकलिङ्गशब्दाः दृष्टाः अस्तु अग्रे गच्छामः इदानीं बहुवचने अपि दृष्टम् इदानीं इतोपि क्रीडाः पश्यामः अनेक क्रीडा त्या आपण पाहूयात बघा प्रथमे चित्रे बालकः किं करोति खादति कथं वदिष्यामः बालकः खादति इति यदि अहं वक्तुम् इच्छामि संतोष खातो कसं बोलणार कथं वदिष्यामः संतोषः खादति संतोषः खादति द्वितीये चित्रे का क्रीडा भवति का क्रीडा बालिका का क्रिया क्षम्यतां का क्रिया क्रीडति क्रीडति यदि अहं वक्तुम् इच्छामि उषा खेळते कथं वदिष्यामि उषा उषा क्रीडति तृतीये चित्रे किं भवति गायति बालकः गायति श्रवणः गायति सिद्धार्थः गायति मुकुन्दः यत्किमपि पुल्लिङ्गः शब्दः अस्ति तत् स्वीकरोतु तं शब्दं स्वीकरोतु गायति चतुर्थे चित्रे का क्रिया भवति त्यजति त्यजति इत्युक्ते किम् टाकून देणे टाकून देणे का त्यजति वदतु कः त्यजति का त्यजति कोण टाकतं कोण स्त्रीलिंग टाकतं अंजली त्यजति लघु लघु वाक्यानि वदामि अनन्तरं बृहत् वाक्यानि वदिष्यामः आदौ आरम्भे लघु लघु वाक्यानि त्यजति पंचमे चित्रे का क्रिया रे देवा का क्रिया पश्यति बालकः पश्यति षष्टमे सर अनेक प्रश्नाला काय होणार प्रणमन्ति होणार का प्रणमन्ति एव एकवचने कथं वदिष्यामः प्रणमति नमति अपि सम्यक् अस्ति प्रणमति इतोपि सम्यक् अस्ति अस्तु खादति क्रीडति गायति त्यजति पश्यति प्रणमति सम्यक् अत्र सर्वेषु चित्रेषु बालकः अस्ति अस्तु इदानीं एताः एव क्रियाः बालिकार्थं कथं वदिष्यामि वदन्तु शीघ्रं बालिकाः खाद्यति खाद्यति न खादति द्वितीय चित्रे बालिका क्रीडति यदि भवन्तः हस्तम् उपरि नयन्ति तर्हि अहं द्रष्टुं न शक्नोमि अस्तु अनम्यूट कृत्वा एव वदन्तु तृतीये चित्रे किं भवति बालिका गायति पंचमे चित्रे किं भवति पंचमे चित्रे त्याजति पंचमे पश्यति चतुर्थे चित्रे किं भवति बालिका त्यजति षष्ठमे चित्रे किं भवति
बालिका प्रणमति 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 अस्तु अस्तु इतोपि सम्यक् अस्माभिः षड् क्रियाः अस्माकं कोशे काय आपण ऍड केल्या योजितवन्तः षड् क्रियाः नूतना क्रियाः इदानीं वयं कति क्रियाः जानीमः इदानीं वयं कति क्रियाः जानीमः षड् क्रिया द्वादश षड् पूर्वम् इदानीं षड् मिलित्वा 12 क्रियाः सम्यक् अग्रे गच्छामः पश्यतु इदानीं पश्यतु हा पठतु प्रथमे चित्रे एतदेव अहं पृच्छामि अत्र पुष्पम् अस्ति एक थोड़ा सा ब्रेक गिवेगा ठीक है कंटिन्यू करूया अत्र अत्र इत्युक्ते किम् आवाज ब्रेक का होता है? रेंज नाही बहुतेक एकमेव कारणं सर्वांना तसाच आवाज येतोय नाही नाही चांगला आवाज येतो नेटवर्क आवाज नेटवर्क clear आहे. नेटवर्क आवाज चेंज करा clear बघा आहे. हे बघा अत्र अत्र इत्युक्ते मराठीमध्ये इथे इथे आहे तत्र तत्र तिथे तिथे ओके कुत्र कुठे कुठे वेर कुठे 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 अन्यत्र इतर ठिकाणी समवेअर बघा बोला अत्र इथे अत्र तत्र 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 अन्यत्र कुत्र वेर कुत्र कुत्र सर्वत्र सर्वत्र सगळीकडे सर्वत्र ओके अत्र अत्र तत्र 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 कुत्र कुत्र अन्यत्र अन्यत्र सर्वत्र सर्वत्र आणि शेवटचं एकत्र एकत्र मराठीमध्ये यथा अस्ति तथैव संस्कृतमध्ये एकत्र एकवारम् अत्र तत्र कुत्र कुत्र अन्यत्र अन्यत्र सर्वत्र सर्वत्र एकत्र एकत्र बघा आता अत्र तत्र तत्र कुत्र अन्यत्र सर्वत्र सर्वत्र एकत्र आणि एकत्र सम्यक अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र एकत्र कः वक्तुमिच्छति इदानीं हस्तम् उपरि नयन्तु अहं द्रष्टुं शक्नोमि कः वक्तुमिच्छति अहं वदामि हा वदतु आम् अत्र हम्म सर्वत्र कुत्र तत्र हम्म अन्यत्र अन्यत्र काय राहिलं हा एकत्र एकत्र इतोपि कः वक्तुमिच्छति वदन्तु अत्र वदन्तु तत्र तत्र सर्वत्र कुत्र एकत्र एकत्र अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र सम्यक् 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 पश्यतु इदानीं अत्र तत्र एव किन्तु अत्र वाक्यानि सन्ति अस्माभिः अपि
वाक्यनिर्माणं करणीयं. बघा, अत्र अत्र पुष्पम अस्ति. पुष्पम, आता तो म तत्र उकारः दृश्यते किन्तु तत्र हलन्त एव अस्ति. अत्र पुष्पम अस्ति, तत्र गृहम् अस्ति, अन्यत्र विद्यालयः अस्ति, पुस्तकं कुत्र अस्ति, सर्वत्र वस्तूनि सन्ति, वस्तूनि एकत्र सन्ति. वस्तूनि एकत्र सन्ति. षड्वाक्यानाम् उच्चारणं पुनः एकवारं करोमि, ध्यानेन शृण्वन्तु. अत्र पुष्पम् अस्ति, तत्र गृहम् अस्ति, विद्यालयः अन्यत्र अस्ति, पुस्तकं कुत्र अस्ति, वस्तूनि सर्वत्र सन्ति, वस्तूनि एकत्र सन्ति. अत्र, तत्र, अन्यत्र, कुत्र, सर्वत्र, एकत्र. इदानीमहं वाक्यनिर्माणं करोमि, भवन्तः सर्वे शृण्वन्तु. भवान् भवती अपि वाक्यनिर्माणं करोतु. पश्यतु, शृण्वन्तु, पश्यतु, शृण्वन्तु. क्रियाद्वयं युगपत् कुर्वन्तु. युगपत् एकाच वेळी. क्रियाद्वयं युगपत् कुर्वन्तु. का का क्रिया? श्रवणं, दर्शनं. क्रियाद्वयं. पश्यतु, बालकः अत्र खादति, श्रवणः तत्र क्रीडति, माधवः अन्यत्र गायति, हितेशः कुत्र त्यजति, वैभवः सर्वत्र पश्यति, गोविंदः काय राहिले? अत्र तत्र एकत्र नाही. प्रणमती. बालिकाः एकत्र नमन्ति. शेवटचं वाक्य आपण एका वचनात करू शकत नाही. अंतिमः एकत्र अव्ययः एकवचने भवितुं न अर्हति. एकवचने एकत्र शब्दस्य प्रयोगः कर्तुं न शक्नुमः. अतः बहुवचने एव प्रयोगं करणीयम्. बालकाः एकत्र नमति. अस्तु, इदानीं भवन्तः वदन्तु, अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र. शीघ्रं शीघ्रं. एकमेकम्, एकैकशः वदन्तु. अत्र, अत्र, तत्र. वाक्यं वदतु. अत्र किं भवति, तत्र किं भवति, अन्यत्र किं भवति. तादृशानि वाक्यानि रचयन्तु. अत्र पुष्पम् अस्ति. अस्ति, असति न, अस्ति. सम्यक्. अस्ति. अत्र पुष्पम् अस्ति. सरलम्. अग्रे एकेकानीच 6 वाक्य सांगायचे. अच्छा. अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र. शीघ्रं शीघ्रं. तत्र रितेशः क्रीडति. सांगा, एकेकाने सांगा. तत्र संतोष दादा 6 वाक्य सांगा. भो संतोष षड वाक्यानि वदन्तु. षड वाक्यानि वदन्तु. तत्र रितेशः क्रीडति. सर्वे शृण्वन्तु. तत्र रितेशः क्रीडति. अत्र, तत्र, कुत्र. समयः नास्ति. अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र. शीघ्रं शीघ्रं. लघु लघु वाक्यानि.
गच्छति आगच्छति क्रीडति खेलति हसति एवमेव। आम्। कः वदिष्यति षड्वाक्यानि? शीघ्रं शीघ्रम्। अन्ये सज्जाः भवन्तु। सर जरा वेळ लागेल. हा, वेळ लागेल त्यांनी वेळ घ्या. जे रेडी आहेत त्यांनी बोला. हा, अत्र अहं शृणोमि अहम् तत्र संस्कृतवर्गः अहं न पठितवन्तः अतः प्रयोगं मा कुर्वन्तु। अत्र अहं पश्यामि सॉरी क्षम्यताम् शीघ्रम्। अत्र आगच्छ यत् पठितं तदेव योजयतु वाक्येषु। अत्र किरण पठति। अत्र किरण पठति। तत्र बालकः क्रीडति। उत्तमम्। अत्र तत्र अभवत्। सर्वत्र। किमपि वदतु। मम पुत्रः सर्वत्र क्रीडति, मम पुत्रः सर्वत्र प्रणमति। ईश्वरः सर्वत्र अस्ति चलति किम्? यदा भवतः समयः भवति तदा वदन्तु। हा, किरण महोदय पूर्णं करोतु। आम्। बालकः सर्वत्र क्रीडति। हा, क्रीडति अभवत्। अस्तु, चिन्ता नास्ति। हा, वदन्तु वदन्तु। षड्वाक्यानि एकवारं शृण्वन्तु। अहं वदामि। वदन्तु। तत्र बालकः क्रीडति, सर्वत्र वर्षाः सन्ति। सन्ति ठीक है ना? हाँ, सीखे। वर्षा भवति। तत्र पुष्पाणि सन्ति। तत्र उद्याने सर्वत्र वायुः सन्ति। सर्वत्र धारणा आधीच वर्षा। ओके ओके ओके। एकत्र शिशु माता शिशु अम्बः अस्ति। नहीं। नहीं ओके। अभी कौन सा बच्चा सर? सर एकत्र बालकाः क्रीडन्ति, एकत्र सर्वे बालकाः छात्राः पठन्ति, एकत्र पुष्पाणि विकसन्ति, एकत्र नृपाः रक्षन्ति। है ना? एकत्र म्हटलं की बहुवचन। अस्तु, सम्यक सम्यक। अहं सर्वत्र पश्यति। पश्यामि। अहं सर्वत्र पश्यामि। आम्, पश्यतु। अहं वदामि। वदतु। अत्र पुस्तकम् अस्ति, तत्र आम्। बालिका प्रणमति। आम्। बालकः कुत्र अस्ति? आम्। गृहः अन्यत्र अस्ति। आम्। ईश्वरः सर्वत्र अस्ति। उत्तमम्। बालकाः एकत्र गायन्ति। बालकाः एकत्र गायन्ति। उत्तमम्। अस्तु, यदि वक्तुं न शक्नुवन्ति चिन्ता नास्ति। वयं चतुर्थे सोपाने भवामः। वयं चतुर्थे सोपाने भवामः, किन्तु प्रयत्नं कुर्वन्तु। अस्तु। सन्तोष महोदय, समयः अभवत्। वक्तुमिच्छति? सर 2 मिनिटं. निमिषद्वयम् इच्छति, वक्तुं न इच्छति। उषा भगिनी, षड्वाक्यानि। अत्र पुष्पम् अस्ति। अस्ति मना। अस्ति। तत्र विद्यालय अस्ति। विद्यालयः संस्कृत शब्द। विद्यालय संस्कृत शब्द नास्ति। विद्यालयः अस्ति। विद्यालयः अस्ति। विद्यालयः। विद्यालयः अस्ति. आपण मराठीत काय बोलतो? विद्यालय। विद्यालय। हा,
देन छत्रम कुत्र अस्ति. उत्तमम. देन सगळीकडे म्हणजे काय काही और सर्वत्र. सर्वत्र. हम्म. वायू सर्वत्र असति. वायुः वायुः सर्वत्र सर्वत्र अस्ति. अस्ति. उत्तमम. हम्म. हा. पर्णम एकत्र असति. आहा. एकत्र अस्ति. ज्यावेळी असणार त्यावेळी बहुवचन वापरणार आपण. पर्णानी वनम वनानी, द्वारम द्वाराणी, पर्णम पर्णानी. पर्णानी पर्णानी एकत्र सन्ति. एकत्र. ओके. पर्णानी एकत्र असते. सन्ति. अस्ति एकवचनम, सन्ति बहुवचनम. सम्यक्. ओके. अस्ति एकवचनम, सन्ति असन्ति. बहुवचनम. हा. तर प्रण वदन्तु. पर्णाम पर्णानि पर्णानि एकत्र असन्ति. सन्ति. उत्तमम्. हम्म. कः वक्तुम् इच्छति? का मी- वक्तुम् इच्छति? मी बोलू? सन्तोषः. भो सन्तोष वदतु. शरदः अत्र अस्ति. आम्. हितेशः तत्र अस्ति. बालिकाः अस्ति. अन्यत्र सन्ति. ज्ञानेशः कुत्र गच्छति? आम्. जलं सर्वत्र अस्ति. उत्तमम्. मित्रम् एकत्र सन्ति. मित्राणि. हे बघा, मित्राणि. एकत्र म्हणजे काय हो? एकत्र एक जण असू शकतो का एकत्र? नाही ना, मित्राणि. सॉरी, मित्राणि. हे सगळ्यांना कळालंय का? सर्वे अवगतवन्तः खलु? यदा एकत्र शब्दं नियोजयामि तदा एकवचनं कथं सम्भवति? सर्वे आम्. बालकाः एकत्र क्रीडन्ति, पुष्पाणि एकत्र विकसन्ति, कन्याः एकत्र परिणयन्ति. अस्तु. कः श्लोकं वदिष्यति मम पश्चात्? मंगल भगिनी. तद काल कोणी म्हटलं होतं? बीना महोदय ह्यः उक्तवती. मंगल भगिनी वदतु. तद्विद्धि प्रणिपातेन. तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया. परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानम्. उपदेक्षन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः. ज्ञानिनस्तत्त्वदर्शिनः. नाही, ज्ञानिनस असं नाही. ज्ञानिनस्तत्त्वदर्शिनः सगळं रस्व. ज्ञानिनस्तत्त्व नाही, ज्ञानी नाही, ज्ञानिनस. ज्ञानिनस्तत्त्वदर्शिनः. नो. ज्ञानिनस्तत्त्वदर्शिनः. ज्ञानिनस्तत्त्वदर्शिनः. अस्तु. किरण भगिनी. तद्विद्धि प्रणिपातेन. तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया. परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानम्. उपदेक्षन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः. ज्ञानिनस्त्वत्तदर्शिनः ज्ञानिनस्तत्त्वदर्शिनः. त्वत्तदर्शिनः
तत्त्वदर्शिनः उत्तमम् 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 हा एषः श्लोकः चतुर्थे अध्याये भवति। एषः श्लोकः कुत्र भवति वदन्तु? चतुर्थ अध्याये। चतुर्थे अध्याये। एषः श्लोकः कुत्र भवति? चतुर्थे अध्याये। अध्यायः कुत्र भवति? भगवद्गीता। अध्याये भवति। अध्यायः पुस्तके भवति, गीतायां भवति। अस्तु, एतस्मिन् श्लोके भगवान् कृष्णः अर्जुनं ज्ञानप्राप्तेः सोपानानि वदन्ति। एतस्मिन् श्लोके भगवान् कृष्णः अर्जुनं ज्ञानप्राप्तेः ज्ञानप्राप्तेः कृते श्लोकं सोपानानि वदति। या श्लोकामध्ये ज्ञान कसं मिळवावं भगवान कृष्ण अर्जुनाला सांगतात बघा। प्रणिपातेन, प्रणिपात इत्युक्ते साष्टांग नमस्कारः। प्रणिपात आदौ किं करणीयम्? आदौ साष्टांग नमस्कारः करणीयः। अनन्तरं किं करणीयः? अनन्तरं सेवा करणीया। सेवा, गुरोः सेवा करणीया। सेवया, सेवायाः अनन्तरं किं करणीयम्? सेवायाः अनन्तरं प्रश्नः करणीयः। शृण्वन्तु, उत्तमानि सोपानि। प्रणिपातः प्रथमं, सेवया द्वितीया, परिप्रश्नः तृतीयं सोपानं परिप्रश्नः। अनन्तरं किं भविष्यति? उपदेक्षन्ति। ते ज्ञानिनः तत्त्वदर्शिनः त्वां ज्ञानम् उपदेक्षन्ति। ते तुम्हाला ज्ञान सांगतील। आधी नमस्कार करायचा, मग सेवा करायची, मग प्रश्न विचारायचा। कोणाला? ज्ञानिनः, जे ज्ञानी आहेत, ज्यांनी शास्त्राचा अभ्यास केलाय त्यांना। तत्वदर्शिनः, ज्यांनी तत्वाला जाणले त्यांना नमस्कार करून, सेवा करून, प्रश्न विचारल्यानंतर काय होतं? ज्ञान प्राप्त होतं, भगवान कृष्ण सांगतात। उत्तम उत्तम श्लोक। चौथा दिवस, चौथा अध्याय। अशा प्रकारे आपण सर्व गोष्टी पाहणार आहोत। आता आपण पुढे जाऊया थोडस। पश्यतु, ओके। पश्यतु क्रीडाः। इदानीम् उत्तमे पुरुषे कथं वाक्यं वदनीयं पश्यामः। सर्वे सज्जाः सन्ति? सर्वे जागृताः सन्ति? आम्। आम्। अहं जागृतः अस्मि, वयं जागृताः सन्ति। पश्यतु, सर्वे पश्यन्तु। अहं खादति, तस्य परिवर्तनं, तस्य क्रियापदस्य परिवर्तनं खादामि। खादति, खादामि। क्रीडति, क्रीडामि। क्रीडामि। गायति, गायामि।
गायामि त्यजति त्यजामि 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 पश्यति पश्यामि नमति नमामि नमामि हसति हसामि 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 गच्छति गच्छामि आगच्छति आगच्छामि गच्छामि लिखति लिखामि वदति वदामि वदामि पठति पठामि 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 धावति धावामि धावामि रक्षति रक्षामि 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 अहं रक्षामि अहं धावामि अहं पश्यामि अहं शृणोमि शृणोमि अहं वदामि अहं ध्यायामि ध्यायामि अहं जपामि जपामि अहं गणयामि लघु लघु वाक्यानि अहं किं किं करोमि सर्वे वदन्तु एकमेकं वाक्यम् अहं किं किं करोमि अहं हस्यामि अहं हसति हसामि अहं हसामि बरोबर हस्यामि नाही हसामि अहं हसति अहं अहं हसति कदापि न भविष्यति अहं हसामि एव उषा हसति रामः हसति तृतीयः पुरुषः उषा महोदया ध्यानेन शृणोतु रामः हसति सम्यक् अहं हसति असम्यक् असाधु हसामि उषा हसति उषा हसति अहं अहं हसन्ति नहीं नहीं, हसामि अहं हसामि हसामि हाँ उषा हसति हसति उषाः हसन्ति हसामि एकवचन युग्मः अस्ति बहुवचन युग्मः अस्ति अहम् आमि युग्मः अस्ति अहं हसामि हसामि शृण्वन्तु सर्वे शृण्वन्तु त्रुटिः मा भवेत् वाक्येषु त्रुटिः मा भवेत् वदन्तु अहं किं किं करोमि अहं गायामि अहं शृणोमि अहं धावामि अहं पश्यामि अहं चलामि अहं खादामि अहं एकमेकम् अहं क्रीडामि अहं क्रीडामि अहं वदामि अच्छा एक बोलायचं एकमेव अहं पठामि अहं पठामि अग्रे हस्तम् उपरि नयतु अहं द्रष्टुं शक्नोमि अन्यथा वदतु अहं लिखामि अहं लिखामि धनश्री महोदय लिखति लिखन्तु किन्तु लेखनं चतुर्थं सोपानमस्ति स्मरन्तु सन्तोष बहु सन्तोष अहं शयामि शयामि न भवति अहं निद्रामि निद्रा ओके शेते धातु भिन्नं भवति धातुः भिन्नः अस्ति शेते शयाते निद्राति उत्तमं सरलं वदन्तु दुसरं बोलू मग दुसरं सांगू अहं निद्रामि अहं निद्रामि अहं जलामि अहं जलामि म्हणजे इत्युक्ते किम् अहं जलामि मी जळतो तळामि असं जल नॉट ज नम अहं पश्यामि अहं पश्यामि अग्रे उषा महोदय वदतु एकं वाक्यं मंगल महोदय वदतु एकं वाक्यम् अहं तिष्ठामि अहं तिष्ठामि तिष्ठतु अहं गच्छामि उत्तमम् अहम् आगच्छामि सा गच्छति भवती आगच्छति अहं गच्छामि
अहं गच्छामि इदानीं सर्वे गच्छन्तु समयः अभवत् किन्तु इतोपि एकं पश्यामः अस्तु उषातै लक्ष देऊ नका हम्म. रामः खादति रामाः खादन्ति अहं खादामि अहं राम खादामि राम खा हा राम शंका जाईल थांबा आता टेन्शनच नाही बघा गच्छ धातू अत्र मया चालयितम् रामः गच्छति रामाः गच्छन्ति अहं गच्छामि आता आपल्याला शिकायचं आहे इदानीं वयम बोला सगळ्या म्हणजे मी 2-4 वाक्य बनवतो व्यवस्थित ऐका रामः गच्छति बघा मी वाक्य बनवतो रामः गच्छन्ति रामा गो अस्तु पश्यतु अहं गच्छामि वयं गच्छामः ओके पश्यन्तु शृण्वन्तु अहं गच्छामि वयं गच्छामः इदानीं सर्वे सर्वान् धातून् चालयामि अहं खादामि वयं खादामः अहं क्रीडामि वयं क्रीडामः अहं गायामि वयं गायामः अहं त्यजामि वयं त्यजामः अहं पश्यामि वयं पश्यामः अहं प्रणमामि वयं प्रणमामः अहं गच्छामि वयं गच्छामः एकमेकं वाक्यं वदन्तु अहं वयं वाक्यद्वयं हा अहं खादामि वयं खादामः उत्तमम् अग्रे अहं पश्यामि उत्तमम् वयं पश्यामः उत्तमम् अग्रे अहं वदामि वयं वदामः वदन्तु सर्वे वदन्तु वदन्तु अहं पिबामि वयं पिबन्ति वयं पिबन्ति पिबामः पिबन्ति रॉंग आहे राईट आपण आता काय बघितलं पिबन्तः करेक्ट पण No. पिबन्ति पण अनेक वचन आहे ना सर पिबा हा पण वयम बरोबर काय येतं पिबामः अच्छा No. उत्तम पुरुष ऐका बघा एवढे वाक्य बनवलेत आपण बघा इथे आहे बघा एकदा पुन्हा बघा सगळ्यांनी वाक्य बनवताना लक्ष द्या वयम गच्छामः अहम गच्छामि वयम शब्देन सह मह एव आगच्छति वयम गच्छन्ति कथम वदन्तु इदानीं हा मंगल महोदय एकवारं पुनः नूतने वाक्ये वदतु अहं खादामि करेक्ट वयं खादामः इदानीं सम्यक् बहु सन्तोष शीघ्रं अहम सर क्रंदमी चालेल का क्रंदमी नाही ना हा तुम्ही रडत असाल तर सांगा आम्ही रडतोय अहम क्रंदामी हा वयम क्रंदामः हा ओके क्रंदाम अजून अहं नमामि गायामि वयं वयं नमामः ओके अहम गायामि
वयम गायामः, अहम नमामि, वयम नमामः. अस्तु. हा, सर ध्यायामी पण चालेल ना? काही ध्यायामी. पण चालेल, तुम्ही बोला. हम्म. किमपि सम्यक् अस्ति, वदन्तु. अहम ध्यायामी, वयम ध्यायामः. वयम ध्यायामः. हा, अग्रे. अहं पठामि वयं पठामः हेच वाक्य तुम्ही मगाशी सांगितलं. नाही बघा. सांगितलं. हो, रेकॉर्डिंग मध्ये बघा. पठामी पठामः. हा, सर जेवण बनवायला आपण काय शब्द घेतलेला? मला आठवत पचामी. पचामी. हा, येस. अहम पचामी, वयम पचामः. उत्तमम्. अद्य किं किं दृष्टम्? अद्य अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र इति षड् अव्ययाः अस्माभिः दृष्टाः. अस्माभिः दृष्टाः षड् अव्ययाः. इतोपि छत्रम् इत्यादि नपुंसकलिङ्गशब्दान् शब्दाः अस्माभिः दृष्टम्. इतोपि एक उत्तमपुरुषे एकवचनं कथं भवति, बहुवचनं कथं भवति अस्माभिः पठितम्. अहं गच्छामि, वयं गच्छामः. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते